संस्कृत भाषा व्यवहारे नास्ति, प्रपंचे एवं या भाषा दैनंदिन व्यवहारे न आसी सा भाषा पुनः व्यवहार पथे आनीता इति तादृशम् उदाहरणम् अन्यत् अस्ति वा इति प्रश्ने कृते एकम् उदाहरणम् अस्ति इज़राइल देशस्य हिब्रू भाषा। हिब्रू भाषायाः पुनरुज्जीवन कथायाः कञ्चित् भागम् अत्र इदानीं भवतां पुरतः निवेदयामि। यथा भवन्तः जानन्ति प्रपंच कूपटे मध्य पूर्व देशानां भागे तत्र इज़राइल इदानीं अस्ति, जेरुसलेम तेषां धार्मिक केंद्रं यथा हिंदूनां काशी वा हरिद्वार वा मथुरा वा अस्ति तथा जेरुसलेम तेषां धार्मिक केंद्रं। त्रिसहस्र वर्षेभ्यः पूर्वं तत्र यहूदी जनाः वासं कुर्वन्ति स्म। यहूद धर्मः यहूद मतं क्रैस्त मतस्य तथा महम्मदीय मतस्य द्वयोः अपि मतयोः मातृमतम्। रोम आक्रमणस्य कारणतः यहूद शासनं तत्र नष्टम् अभवत्। अनन्तरं रोम शासनम् आसीत्, रोम जनाः यहूद जनानाम् उपरि नानाविध अत्याचारादि आक्रमणं कृत्वा तान् जनान् ततः पलायितवन्तः। यहूदीयाः स्वदेशं परित्यज्य प्रपञ्चस्य अन्यान्यदेशान् गतवन्तः, शाश्वताय मातृभूमिं परित्यज्य गतवन्तः। सामान्यतः सार्धद्विसहस्रवर्षेभ्यः पूर्वम् अधिकांशजनाः मातृभूमिं परित्यज्य प्रपञ्चस्य अन्यान्यराष्ट्रेषु गतवन्तः, तथा ते अन्यदेशान् गत्वा तत्र तत्प्रदेशीयभाषां तत्र क्रमशः स्वायत्तीकृतवन्तः। बालाः अपि यस्मिन् प्रदेशे जाताः तत्र तस्य देशस्य भाषां स्वीकृतवन्तः। जर्मन् देशे जर्मन् भाषा, रष्या देशे रूस् भाषा एवम् अन्य अन्य भाषां स्थानीय प्रादेशिकभाषां ते सर्वे अभ्यस्तवन्तः। क्रमशः त्रिशतचतुश्शतवर्षेषु यहूदीयाः सर्वेपि मातृभाषां परित्यज्य प्रादेशिकभाषां स्वीकृतवन्तः। परिणामतः एकः अपि शिशुः, एकः अपि बालः बालिका वा माता वा गृह अन्यः वा हिब्रुभाषायां सम्भाषणं न कृतवान्। द्विसहस्रत्रिशतवर्षाणि यावत् हिब्रुभाषा व्यवहारे न आसीत्। भाषाशिक्षणविदां शब्दानुसारं मृतभाषा आसीत् द्विसहस्रत्रिशतवर्षाणि यावत्। परन्तु हिब्रुभाषा तेषां धार्मिकमन्दिरेषु सेनगाग् इति उच्यते तत्र प्रार्थनासु हिब्रुभाषा प्रयुज्यते स्म। शास्त्रगोष्ठ्यः तेषां मतान् मतावलम्बिगोष्ठ्यः चर्चाः हिब्रुभाषायां भवन्ति स्म। केचन विद्वांसः हिब्रुभाषायां कवितारचनां काव्यनिर्माणं कुर्वन्ति स्म।
एवं तावदेव तस्य सीमितमासीत्। यथा इदानीं भारतदेशे संस्कृतस्य स्थितिः अस्ति, देवालयेषु केवलं हिब्रू, तेषां प्रार्थना मन्दिरेषु हिब्रू प्रयोगः, हिब्रू पाठः च, पण्डितानां विदुषां मध्ये काव्यरचनायाम् अथवा अन्य वैदुष्यपूर्णचर्चासु हिब्रू प्रयोगः आसीत्। तथैव एतदेकं यथा भारते संस्कृतभाषां देवभाषा इति वदन्ति, तत्र हिब्रू भाषाम् अपि टङ्ग् आफ् दि प्रोफेट्स् इति वदन्ति स्म। देवभाषा इत्येव अर्थः, तस्य अर्थः टङ्ग् आफ् दि प्रोफेट्स् इत्येव प्रसिद्धिः हिब्रू भाषायाः। तृतीयं, यथा अत्र संस्कृतेन शुद्धया गिरा शुद्धया भाषया सम्भाषणीयम् इत्यस्ति, तत्रापि हिब्रू भाषायाम् असमीचीनतया अशुद्धभाषया न वक्तव्यम् इति एकं, तदुपरि तत्र सामान्यदैनन्दिनजीवने सामान्यव्यवहारेषु धार्मिकविचारं विहाय सामान्यव्यवहारविषयः हिब्रू भाषया न प्रकटनीयः, प्रकट्यते चेत् पापं, भाषा अपवित्रा भवति, पापम् इति एवं धारणाः आसन्। एवम् एतादृशाभिः एतादृशीभिः धारणाभिः द्विसहस्रत्रिशतवर्षाणि यावत् हिब्रू भाषा प्रपञ्चे ग्रान्थिकभाषारूपेण आसीत्, व्यवहारभाषारूपेण न आसीत्। परन्तु गतशतमाने विशेषतया तत्र क्रिस्तशतम् अहमत्र आङ्ग्लभाषायां वदामि सौकर्यार्थं भवता, तन्नाम एकसहस्र अष्टशतपञ्चाशत् तत्काले 1850s मध्ये प्रपञ्चे ये यहूदियाः अन्यान्यदेशेषु निवसन्ति स्म तेषु काचित् जागृतिः उत्पन्ना। एते यहूदियाः परिश्रमशीलाः बुद्धिमन्तः, तत्तद्देशं गत्वा तत्र वाणिज्यादिकम् अथवा अन्य परिश्रमपूर्वक उद्योगं कृत्वा ते यथेष्टं धनं सम्पादितवन्तः, श्रीमन्तः जाताः, परिणामतः स्थानीयजनाः असूयां प्रकटितवन्तः, द्वेषं प्रदर्शितवन्तः, एतेषाम् उपरि आक्रमणं कुर्वन्ति स्म, ताडयन्ति स्म, एतेषां धनं गृहं वस्तूनि सर्वाणि नयन्ति स्म, तथैव तत्र शासनेन एतेषां मारणं क्रियते स्म। एकैक यहूदगृहतः प्रथमपुत्रः, द्वितीयपुत्रः एवं द्वौ, एकः वा द्वौ वा त्रयः सैन्यं प्रविशेयुः इति आग्रहः क्रियते स्म। एवं दौर्जन्यं प्रकट्यते स्म एतेषाम् उपरि। तस्य परिणामतः तेषां मनस्सु, सर्वदेशेषु विद्यमानानां यहूदियानां मनस्सु असन्तृप्तिः, असन्तोषः, स्वजीवनस्य भविष्यतः विषये तत्र संशयः अथवा सेक्युरिटि अभावः एतद् आसीत्। तथैव तेन सह तेषां मातृभूमिप्रेम एतदपि वृद्धमभवत्। तेषु विचारः मातृभूमि एतत् करणीयं, मातृभूम्याः स्मरणम् अधिकम् अभवत्। एतस्मिन्नेव अवधौ रष्यादेशे एकस्मिन् कुटुम्बे तत्र पुत्रद्वयम् आसीत्, बालद्वयम्। द्वितीयः बालः, सः अति अल्पवयस्कः, सः एकस्मिन् दिने पश्यन्नेव अस्ति, तत्र रूस् जनाः केचन सार्वजनिकाः आगत्य एतस्य पितरं नीत्वा तत्र बहिः गृहस्य पुरतः, गृहस्य अन्तस्तात् बहिः, पिता चर्मकारः वा किमपि आसीत्, बहिः नीत्वा तं गृहस्य पुरतः एव एकैकम् अङ्गं कर्तयित्वा मारितवन्तः पितरं। तदनन्तरं सः
सा माता एकं शिशुं अन्यत्र बंधुगृहं प्रेषयति तत्र एषः तिष्ठतु नो चेत् एतस्य रक्षणं न भवेत् इति अग्रजं तत्र बंधुगृहे एषः बालः वार्तां श्रुतवान् यत् एतस्य अग्रजं सैन्यं प्रति नीतवन्तः एतमपि नेतुम् आगच्छेयुः इति सैन्ये सैन्यं प्रविशति चेत् तत्र युद्धे मरणम् इत्येव निश्चितमासीत् यतः सैन्यं तत् दुर्बलमासीत् सैन्यम् अतः एषः माता अत्र आगत्य भवान् कुत्रापि पलायनं करोतु इति पञ्चवर्षीयबालम् उक्तवती कुत्रापि गच्छतु इति एवं मा बन्धुगृहतः अपि मातुः द्वारा निष्कासितः सः बालः पञ्चवर्षाणि वा तावत् किञ्चित् कालं कतिचन वर्षाणि तत्रैव तत्प्रदेशे एव अन्यान्यगृहेषु अटन् आसीत् एवम् अटन् अटन् अष्टवर्षीयः यदा जातः सः फ्रान्स् देशस्य सीमाप्रदेशं पादाभ्यामेव बालः इतर एतादृशजनाः वलसे इति कन्नडभाषायाम् उच्यते एवम् एकप्रदेशतः अन्यप्रदेशं गच्छन्ति प्रदेशान्तरं गच्छन्ति तैः सह सः बालः एकं लघु नगरम् आगच्छति तत्र सः निर्गतिकः केऽपि परिचिताः न सन्ति एक तेषां यहूदप्रार्थनामन्दिरम् आगच्छति तत्र सः एकः गुरुः आसीत् कर्मगुरुः सः एतं स्वीकरोति तत्र एतस्य भोजन इत्यादिकं कारयति तत्र प्रार्थनामन्दिरे भूतले तस्य वासः आसीत् एक एव बालः आसीत् क्रमशः सः तत्रैव पठनमपि आरब्धवान् एकस्मिन् दिने तस्य कर्मगुरुः यः आसीत् तत् सः अत्यन्त बुद्धिमान् प्रभावी तत्काले आधुनिकदृष्टिकोणवान् जनः आसीत् तेन लिखितं किञ्चित् पुस्तकं हस्तलिखितम् अप्रकाशितं हस्तलिखितं किञ्चित् पुस्तकम् एषः बालः रात्रौ सिक्तवर्तिकादीपे पठति स्म प्रार्थनामन्दिरस्य निर्वहणासमित्याः केचन प्रमुखाः अकस्मात् प्रार्थनामन्दिरम् आगतवन्तः आगत्य एतं बालं दृष्टवन्तः सः बालः एकं पुस्तकं पठति स्म पुस्तकं हस्तलिखितपुस्तकं किं पुस्तकम् इत्युक्ते रोबिन्सन् क्रूसो इति यः कविः अस्ति तस्य कवेः कथानाम् आधुनिककथाः ताः तत्काले आधुनिककथाः तासां कथानां हिब्रु अनुवादम् एषः धर्मगुरुः कृतवान् आसीत् तदेषः पठति स्म ते एतत् दृष्ट्वा क्रुद्धास्सन्तः एतं ताडयति यतः तेषां मनसि आसीत् तदा एतादृश आधुनिककथानां हिब्रु अनुवादकरणं पापकार्यम् इति एतं ताडयित्वा रात्रौ बालं बहिः निष्कासयति ततः पुनः एषः अन्यत्र गच्छति परन्तु सा घटना एतस्य बालस्य मनसि शाश्वतरूपेण चित्रिता भवति पुनः पुनः स एव प्रश्नः तस्य मनसि बालस्य मनसि भवति स्म रोबिन्सन् कथाः किमर्थं हिब्रुभाषायां न भवेयुः इति अन्यत् किमपि सः न अवगच्छति स्म केवलम् एषः प्रश्नः तस्य मनसि पुनः पुनः भवति स्म एवं परन्तु पठनीयम् इति तस्य मनसि जिज्ञासा तदा एव उत्पन्ना आसीत् पुनः एवम् अन्यान्यस्थानेषु गत्वा गत्वा किञ्चित् कालानन्तरं सः अन्यस्मिन् नगरे एकस्य आढ्यस्य यहूदी आढ्यस्य यहूदीजनस्य गृहं प्राप्नोति सः तत्र वणिक् तस्य पञ्चपुत्र्यः पुत्रः न आसीत् एतं बालम् अस्तु इति स्वीकृतवान् स्वगृहे स्थापयित्वा एतस्य शिक्षणव्यवस्थां कृतवान् तत्र या ज्येष्ठपुत्री सा एतस्य अपेक्षया वर्षद्वयं ज्येष्ठा आसीत् चतुर्भ्यः वर्षेभ्यः सा ज्येष्ठा आसीत् सा एव एतम् आरम्भे पाठितवती
तत्र पाठः इत्युक्ते तेषां धर्मग्रन्थः ओल्ड् टेस्टमेण्ट् हिब्रू भाषायाम् अस्ति. तत्र तस्य पाठः एव आरम्भे, तस्य पाठः, अनन्तरम् अन्य फ्रेञ्च् भाषापाठः इत्यादि एवं पाठः प्रचलति स्म. अनन्तरं सः विद्यालये, तत्र ग्रामर् स्कूल्स् इति तदा भवति स्म, अन्य विद्यालयमपि गतवान्, अध्ययनं प्रवर्तते स्म. लघुबालः नाम तदा त्रयोदशवर्षाणि वा चतुर्दशवर्षाणि वा एवं कतिचन जातानि स्युः, मम इदानीं स्पष्टं स्मरणं नास्ति. तावति काले एषः एवं तदा हिब्रू अभ्यासं करोति स्म, किञ्चिदेव हिब्रू ज्ञातवान् आसीत्. एकस्मिन् दिने नगरस्य बहिर्भागे किञ्चित् शिखरमासीत्, तत्र गतवान्. शिखरं गत्वा उपरि उपविष्ट्वा चिन्तयन् आसीत् हिब्रू, तत्र रोबिन्सन् कथा, सा घटना, हिब्रू भाषा, तथैव अन्यजनानां भाषा, तथा स्वस्य मातृभूमिविषये तत्र तावति काले तेन ज्ञानं प्राप्तमासीत्. मम एवं मातृभूमिः अस्ति, मम मातृभाषा अस्ति, मम भाषा हिब्रूभाषा, परन्तु अन्ये सर्वे स्वमातृभाषायां वदन्ति, किमर्थम् अहं मम भाषायां न वदामि? एवं विचारतरङ्गाः उत्पन्नाः. तथैव तस्य ज्ञानेन विना सः सहजतया हिब्रूभाषायां भाषणम् आरब्धवान्, स्वचिन्तनानि सर्वाणि हिब्रूभाषायां प्रकटयितुम् आरब्धवान्. यदा सः हिब्रूभाषायां स्वविचारप्रकटनम् आरब्धवान्, तस्य ज्ञानेन विना तस्य शरीरे कश्चन अपूर्वः सञ्चारः, विद्युत्सञ्चारः इति तरङ्गसञ्चारः जातः. सः तस्य तत्र सोढुं न शक्तवान्, अपूर्वम् आनन्दं प्राप्तवान्. इतोपि चिन्तितवान्, यदि अहं मम मातृभाषां वदामि चेत् एतावान् आनन्दः लभ्यते, किमर्थं वा एतम् आनन्दम् इतरेभ्यः अपि अहं न दद्याम्? धावन्नागतवान्, नगरमागतवान् धावन्नेव. तस्य मित्राणि सन्ति, तानि मित्राणि अन्विष्टवान्, परन्तु तानि मित्राणि सर्वे एकम् उपहारगृहं गतवन्तः आसन्, तत्र धावितवान्, ते तत्र उपविष्टाः आसन्, तेषाम् उत्पीठिकायां तत्र तैः सह एषः अपि गत्वा उपविष्टवान्, हिब्रूभाषायां भाषितुम् आरब्धवान्. महान् कोलाहलः जातः उपहारगृहे, किम् एषः हिब्रूभाषायां वदति इति महान् कोलाहलः. ततः एषः निष्कासितः, पुनः गृहमागतवान्. अनन्तरं बहूनि दिनानि, मासाः यावत् एषः एव विचारः एतस्य मनसि भवति स्म. गृहे अपि हिब्रूभाषायां भाषितुं प्रयत्नं करोति स्म, यस्मिन् गृहे निवसति सः तस्मिन् गृहे. परन्तु तथा तत्रापि अनुकूलप्रोत्साहनं नासीत्, विरोधः आसीत्. एवं तादृशसन्दर्भे तस्मिन् ग्रामे तस्य अध्ययनं समाप्तम् अभवत्. अतः अधिकम् अध्ययनं करणीयम् इति, वैद्यकीयं पठनीयम् इति तम् अनन्तरं पेरिस् नगरं प्रेषयति वैद्यकीय अध्ययनार्थं. पेरिस् नगरम् आगतवान्, वैद्यकीयमहाविद्यालये प्रविष्टवान्. यद्यपि दिने वैद्यकीयं पठति, तथापि अधिककाले तस्य मनसि हिब्रूभाषासम्बन्धिविचाराः एव पुनः तरङ्गायन्ते. हिब्रूभाषा वक्तव्या, तत्र तत् करणीयम् इति सः प्रकोष्ठे तत्र स्वयं कर्तुम् आरब्धवान्. तथैव तत्र अन्यजनानां सम्पर्कम् आरब्धवान्, हिब्रू कार्यस्य आरम्भं कृतवान्. द्वित्राणि वर्षाणि सः अधीतवान्, तावति काले तत्र कार्यमपि आरब्धम् आसीत्. तेन अन्यान्यजनानां सम्पर्कः आरब्धः, लेखनकार्यमारब्धं. तदा हिब्रूमतसम्बन्धे काश्चन पत्रिकाः प्रपञ्चे अन्यान्यदेशेषु 5-6 पत्रिकाः हिब्रूभाषायां प्रकाश्यन्ते स्म. तत्र हिब्रूधार्मिकविचारसम्बन्धि, तत्र क्षम्यतां, हिब्रूभाषायां पत्रिकाः नासन् ताः, क्षम्यताम्, अन्यभाषासु, तत्तत् प्रदेशभाषासु हिब्रूजनानां पत्रिकाः आसन्. एषः यहूदीयानां जागरणं करणीयम् इति चिन्तितवान्. तावति काले इस्रेल् देशस्य स्वातन्त्र
संग्राम संबंधी अथवा स्वदेश विचाराणाम अपि तत्र विचारः प्रचलति स्म। तत्र तदा टर्की शासनम् आसीत् इज़राइल देशे। टर्की शासनतः इज़राइल विमोचनं करणीयम् इति विचाराः अपि पत्रिकासु लिख्यन्ते स्म। एषः एकं लेखनं सज्जीकृतवान्। लेखनस्य नाम आसीत् द मैटी क्वश्चन् इति लेखनम् आसीत्। लेखनस्य एतद् शिरोनाम आसीत्। तत् लेखनं पत्रिका तस्यैचित् पत्रिकायै प्रेषितवान्। ते एतद् न प्रकाशयामः इति उक्तवन्तः। अन्यस्यै पत्रिकायै प्रेषितवान्, ते न प्रकाशयामः इति उक्तवन्तः। बह्वीभिः पत्रिकाभिः प्रकटयितुं निराकरणं कृतम्। कारणम् एतावदेव, तस्यां भाषा तस्मिन् लेखने सः विचारं प्रकटितवान् आसीत् यत् हिब्रु भाषायां सम्भाषणं करणीयम् इति। स एव प्रधानः अंशः आसीत्। एवं सर्वाभिः पत्रिकाभिः निराकृतं लेखनम् अन्ते एकया पत्रिकया प्रकाशनस्य अङ्गीकारः दत्तः। तत्र एतत् प्रतिपादनमासीत्। वस्तुतः इज़्रेल् देशनिर्माणस्य, हिब्रू भाषायाः पुनरुज्जीवनस्य च विचारद्वयं प्रप्रथमं तस्मिन् लेखने प्रकटितम् अभवत्। सः एवं प्रतिपादनं कृतवान्, सर्वेषामपि जनाङ्गानां स्वीया स्वीया मातृभूमिः इति एका मातृभूमिः भवति। एवमेव यहूदीयानां मातृभूमिः इज़्रैल् देशः इति एकः विचारः। अतः तत्र मातृभूमेः बन्धविमोचनार्थं प्रयत्नः करणीयः, युद्धं करणीयम् इति एकः विचारः। द्वितीयः विचारः, यथा जनाङ्गस्य एकं राष्ट्रं मातृभूमिः इति अस्ति, तथैव एकस्य राष्ट्रस्य एका भाषा अस्ति, जनाङ्गस्य एका भाषा अस्ति, राष्ट्रभाषा अस्ति, सा भाषा हिब्रुभाषा। तया हिब्रुभाषया पुनः व्यवहारः करणीयः। प्राचीनकाले व्यवहारः आसीत्, पुनरपि व्यवहारः करणीयः। भाषा पुनरुज्जीवनीया, सर्वैः सर्वसन्दर्भेषु हिब्रुभाषया वक्तव्यम् इति विचारः प्रकटितः। यदा तद् लेखनं प्रकटितम् अभवत्, प्रपञ्चस्य सर्वेभ्यः कोणेभ्यः सर्वे यहूदीयाः यहूदिनायकाः तस्य खण्डनं कृत्वा तां पत्रिकामपि बहिष्कृत्य लेखनानि लिखितवन्तः, इतरासु पत्रिकासु। अनन्तरं कतिचन मासाः यावत् तत्र पत्रिकासु लेखनयुद्धं प्रचलति स्म, खण्डनमण्डनादिकम्। एषः अपि तथैव खण्डनं कृतवान्, तेषां वादस्य पुनः खण्डनं करोति स्म। एवं महत् वाक्युद्धं प्रचलति स्म पत्रिकालेखने। कतिचन वर्षाणि एतत् जातम्। तावति काले एतस्य अनुयायिनः अपि केचन निर्मिताः अभवन्। एषः अन्ये तावति काले तस्य अनारोग्यमासीत्। वैद्यः उक्तवान् क्षयरोगः अस्ति इति। क्षयरोगः इति वैद्यैः एतद् कृतम्। इतः परम् एतस्य आयुः एकवर्षम् अष्टमासाः इति वैद्यः घोषितवान्। ततोप्यधिकम् एषः न जीविष्यति इति। तद् तस्य मित्राणि अपि ज्ञातवन्तः। एतस्मिन्नेव समये अन्यस्यां पत्रिकायाम् एकं लेखनमागतं यत् एषः अत्र फ्रान्स् देशे पेरिस् नगरे उपविश्य इज़्रेल् देशविषये, तत्र इज़्रेल् बन्धविमोचनं करणीयम् इति। तत्र एषः अन्यमपि विचारं प्रकटितवान् पत्रिकासु, लेखनानि लिखितवान्। एकः महान् विचारः भविष्यतः इज़्रेल् स्वातन्त्र्यप्राप्तौ, एतदपि महत् कारणम्। एषः लिखितवान् यत् तत् प्रपञ्चस्य भिन्नभिन्नदेशेषु निवसन्तः यहूदीयाः सर्वे इज़्रेल् देशं गत्वा तत्र अरब् जनतः, टर्की महमदीयाः सन्ति खलु, तेभ्यः भूमिं क्रीत्वा, एतेषां धनबलमस्ति, धनं दत्त्वा भूमिं क्रीत्वा तत्र क्रमशः लघु लघु भूप्रदेशः स्वाधीनः करणीयः। एवं तत्र अस्माकं जनवसतिः वर्धनीया, वसति संख्या वर्धनीया इति विचारं मण्डितवान् आसीत्। सर्वे
एतस्य विरोधिनः पत्रिकासु लेखनेन उपहासं कृतवन्तः एषः अत्र उपविश्य जनानाम् उपदेशं करोति इति एषः वैद्यकीय विद्याभ्यासम् अर्थे एव त्यक्त्वा निश्चयं कृतवान् यत् अहम् इस्रेल् तत्र गच्छामि जेरुसलेम् गच्छामि तत्रैव तदेव मम कार्यक्षेत्रं करोमि इति अतः पूर्वं तस्य यः पितृतुल्यः आसीत् तत्र आगच्छति आगत्य विचारं तावति काले सः युवकः जातः आसीत् स्वविचारं मण्डयति सः वदति पितृकल्पः सः वदति भवान् गच्छति चेत् तर्किशासनं भवन्तं सुलभतया न तत् करोति अङ्गीकरोति कारागृहे स्थापयति ते जानन्ति भवान् विरोधी इत्यादि इत्यादि जानाति परन्तु एषः स्वसङ्कल्पम् उक्तवान् अस्तु इति तैः अङ्गीकारः दत्तः तदा तत्र या तस्य गृहस्य ज्येष्ठबालिका सा हेम्डा इति तस्याः नाम क्षम्यतां डेबोरा इति तस्य नाम हेम्डा इति न डेबोरा इति तस्याः नाम सा एतस्यापेक्षया किञ्चित् ज्येष्ठा च एतं पाठितवती च सा उक्तवती अहमपि भवता सह आगच्छामि अहं मम भवदुपरि अनुरागः अस्ति अहमपि आगच्छामि इति एषः एकमेव विषये उक्तवान् यत् अहं तु सङ्कल्पं कृतवान् यत् जीवने अहं हिब्रुभाषया एव सर्वदा व्यवहारं करोमि इति भवत्याः कष्टं भवेत् इति सा हिब्रुभाषायां सम्भाषणं न जानाति स्म हिब्रु केवलं प्राथमिकविषयान् सा जानाति स्म अत्यन्त आल्फबेट्स् इव तावदेव प्राथमिकविषयान् जानाति स्म अधिक एतत् न जानाति स्म वस्तुतः सा एतं फ्रेञ्च् भाषाम् इत्यादिकम् अधिकं पाठि गणितं च अधिकं पाठितवती आसीत् अन्येषां भाषाविदाम् अथवा इतिहासकाराणां दृष्ट्या सा हिब्रुभाषा न जानाति इत्येव इतिहासकाराः लिखन्ति अन्ते एषः अङ्गीकृतवान् सा अपि अङ्गीकृतवती मातापितरः अङ्गीकृतवन्तः तेषां प्रार्थनामन्दिरं गत्वा तत्र विवाहः भवति विवाहदिने एव ते नौकायां इस्रेल् प्रति ते प्रस्थिताः भवन्ति यथा भूमार्गेण गमनस्य मध्ये अन्यशासनमस्ति वेस्ट् बेङ्क् गत्वा तत्र प्रवेशः करणीयः तेषां समीपे किमपि पास्पोर्ट् इत्यादिकं किमपि नास्ति चोरमार्गेण गन्तव्यमासीत् नौकायाम् आरम्भं कृतवन्तः प्रयाणं तत्रैव पत्नीम् उद्दिश्य हिब्रूपाठस्य आरम्भः कृतः प्रथमदिने एव हिब्रूपाठः सा फ्रेञ्च् भाषायां वदति स्म एषः हिब्रूभाषायामेव वदति हिब्रूमाध्यमेन पाठनं करोति स्म या भाषा पाठ्यते सा भाषा तया भाषया पाठनीया इति वयं यद्वदामः तस्य प्रप्रथम आरम्भः तत्र अभवत् नौकायां गमनसमये एव पाठः भवति स्म तत्रैव वचनं स्वीकृतवान् ततः इतः परं हिब्रुभाषायामेव वक्तव्यम् इस्रेल् देशे पादार्पणं कृत्वा पादार्पण अनन्तरं यदा कदापि फ्रेञ्च् भाषा न वक्तव्या इति वचनं स्वीकृतवान् तत्र पादस्थापनानन्तरं हिब्रुभाषायामेव पवित्रमातृभूम्यां पवित्रभाषया एव व्यवहारः करणीयः इति यं शब्दं यं वाक्यं यत् वक्तुं न शक्नोति न जानाति मौनं तिष्ठतु इति अस्तु इति अङ्गीकृतम् ततः एव इस्रेल् प्रवेशानन्तरं तत्र गच्छन्ति एकं नगरं पूर्वपरिचितः एकः आसीत् सः तत्र एकां पत्रिकां चालयति स्म तत्र गत्वा तस्य गृहे दिनद्वयम् उषितम् अनन्तरम् उद्योगः आवश्यकः सः पत्रिकाकारः अक्षरसंयोजनकार्यं दत्तवान् वेतनमधिकं दातुं न शक्नोमि इति उक्तवान् भवतु नाम इति अङ्गीकृतं दिनद्वयं मम गृहे स्थातुं शक्यते इति उक्तम् अङ्गीकृतं दिनद्वयाभ्यन्तरे अन्यगृहं प्राप्तव्यं पाकादिकं कर्तुं पात्राणि एतानि एतानि क्रेतव्यानि हस्ते किमपि धनं नास्ति चिन्तितवन्तः मार्गः नास्ति गृहमेकं प्राप्तं
परंतु तत्र अग्रिम धनम एडवांस रूपेण धनम दातव्यम पात्राणि क्रेतव्यानि एष डेबोरा पत्नी स्वीय आभरणानि निष्कास्य हस्ते यानि कंकणानि आसन् सुवर्ण कंकणानि दत्तवती तद् विक्रीय पात्राणि क्रीतवन्तः गृहं स्वीकृतवन्तः ततः तत्रैव त्यागस्य आरम्भः ततः अभवत् एवम् अग्रे जीवनं तेषां पत्रिकासु लेखनं क्रमशः हिब्रू भाषायामेव लेखनम् आरब्धवन्तः हिब्रू भाषायां कथाः लेखितुम् आरब्धवन्तः एवं तदा विरोधस्यापि आरम्भः अभवत् एते हिब्रू भाषायामेव सम्भाषणं कुर्वन्ति सत्परितः सर्वत्र विरोधः यतः तत्र जनाः सर्वेपि अत्यन्तं साम्प्रदायिकाः वेशभूषणं साम्प्रदायिकं जनानां विरोधः न सम्पादनीयः इति कारणतः जनाः विरोधं कुर्मश्चेत् तेषां मध्ये वयं कार्यं कर्तुं न शक्नुमः इति एषः यदा आजीवनं तत्र सूट् धृतवान् सः सूट् सर्वं परित्यज्य तेषां साम्प्रदायिकवेषम् आरब्धवान् एवं महिलाभिः अपि तत्र साम्प्रदायिकवेषः अस्ति सा तदा आरब्धवती परन्तु हिब्रू सम्भाषणविषये विरोधः आसीत् हिब्रू भाषायां नवीनविचाराः न वक्तव्याः इति तद्विषये विरोधः आसीत् परन्तु विरोधानां मध्ये एव ते जीवनं कृतवन्तः द्वौ अपि षण्मासाभ्यन्तरे सा हिब्रू भाषायां निरर्गतया वक्तुं समर्था अभवत् यदा कदापि ते हिब्रू भाषायाम् एव वदन्ति स्म परन्तु जनाः विरोधं प्रकटयन्ति स्म कियत्पर्यन्तं विरोधः इत्युक्ते मार्गे एते हिब्रू भाषायां वदन्तः गच्छन्ति चेत् गृहे यः शुनकः भवति शुनकं मोचयन्ति स्म शुनकः गत्वा दर्शनं करोतु पापिनः ते इति तावत्पर्यन्तं विरोधः आसीत् पत्रिकाः या लेखनम् एकवारं प्रेमकथा एका हिब्रू भाषया तैः प्रकाशिता तस्य परिणामतः सा पत्रिकाया प्रप्रथमं यदा प्रकाशितं तदा सर्वाः प्रतिकृतयः जनैः सार्वजनिकरूपेण पठिता एवं विरोधाः आसन् परन्तु एतेषाम् अनुयायिनः प्रोत्साहकाः अपि केचन आसन् अतः एतेषां धैर्यदानकारणतः कार्यम् अग्रे चलति स्म एकस्मिन् दिने एवम् एषः ततः पूर्वम् एषः किं कृतवान् तस्य तावत् एतद् फ्रान्स् देशस्य एतद् आसीत् ऐडेण्टिटि कार्ड् इति परिचयपत्रं तस्य हस्ते आसीत् तत्र गत्वा टर्की शासनं गत्वा तत्र एतद् क्षित्वा अहं टर्की प्रजा भवामि इति तत्र प्रजात्वं स्वीकृतवान् अपि च नामपरिवर्तनं ततः पूर्वं तस्य अन्यत् किमपि नाम आसीत् मम न स्मर्यते बेन् यहूदा इति हिब्रू नाम स्वीकृतवान् स एव बेन् यहूदा सा अपि अन्यत् नाम स्वीकरोति तद् किमपि अन्यत् नाम भवति एवं बेन् यहूदा डेबोरा मार्गे गच्छन्ति स्म गमनसमये हिब्रू भाषायां सम्भाषणं कुर्वन्तः गच्छन्ति कश्चन एतत् दृष्ट्वा हिब्रू भाषां श्रुत्वा चकितः तत्रैव स्थितवान् तेषां पुरतः ते पुरतः आगच्छन्ति अत्रैव चकितः सन् तानेव पश्यन् स्थितवान् तेपि किमिति स्थगितवन्तः तेषां पृष्टवान् कस्यां भाषायां वदन्ति हिब्रुभाषा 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 मृतभाषा खलु तदा शान्तः सः बेन् यहूदा उक्तवान् अहं जीवामि मम पत्नी जीवति आवाभ्यां द्वाभ्यामपि हिब्रुभाषायाम् एव व्यवहारः क्रियते अतः हिब्रुभाषा अपि जीवति इति उक्त्वा साक्षात् अग्रे गतवान् केन विश्वासेन उक्तवान् सः स्वयं सः हिब्रुभाषायां वदति स्म पत्नी अपि वदति स्म तेन आत्मविश्वासेन तावदेव उत्तरम् तस्य उत्तरस्य निरीक्षामेव न कृतवान् अग्रे गतवान् एतादृशप्रसङ्गाः जीवने प्रतिदिनं दृश्यन्ते स्म तावति काले तेषां विवाहः एक अशीति एकसहस्र अष्टशत अशीतितमे वर्षे विवाहः जातः आसीत् वर्षद्वयम् अतीतं द्व्यशीतितमे वर्षे सा गर्भवती जाता द्व्यशीतितमे वर्षे 1882 मध्ये प्रसूतिव्यवस्था करणीया
वैद्यस्य योजनं करणीयं धनं नास्ति अस्ति काचित् ग्राम महिला काचित् योजिता प्रसूति दिनं सन्निहितं वेद सा आहूता कर्मकरी महिला आहूता परंतु एषः द्वारे एव स्थित्वा तां कर्मकरी महिलां बोधयति भवत्या अन्तः संभाषणं न करणीयं प्रसूति काले भवत्या मौनं स्थातव्यम् इति आज्ञां दत्तवान् वचनं स्वीकृतवान् कारणं एतावदेव सा हिब्रू भाषां न जानाति स्म सा ग्राममहिला हिब्रू भाषां न जानाति मम नवजातपुत्रः हिब्रू भाषां विना अन्यभाषां न शृणुयात् इति एतस्य विचारः तथैव सा अङ्गीकृतवती प्रसूतिः अभवत् सा महिला ग्राममहिला मौनमेव आसीत् अनन्तरं प्रतिदिनं सा सेवार्थमागच्छति कदापि न भाषते एषः अपि द्वारे एव स्थित्वा कर्णम् आकर्णयति तावदेव न तत्र जनानां प्रथा आसीत् यासां महिलानाम् अपत्यं नास्ति ताः महिलाः आगत्य नवजातशिशुं लालयन्ति चेत् तत्र पञ्च एकपक्षाभ्यन्तरे वा कतिचित् दिनाभ्यन्तरे यदि शिशुं स्व अङ्के स्थापयन्ति अपत्यं भवति इति तत्र श्रद्धा आसीत् तदर्थं काश्चन महिलाः आगच्छन्ति स्म सर्वासां सकाशात् एषः वचनं स्वीकरोति कुर्वन्तु परन्तु न भाषणीयं न भाषणीयम् इति एवमेव अन्तः त्यजति एतत् करोति एवं तत्र दिनानि गतानि तस्य नामकरणं कृतवन्तः बेन् यहूदा इति क्षम्यतां बेन् सियोन् इति सियोन् इत्युक्ते सिंहः बेन् इत्युक्ते पुत्रः इत्यर्थः बेन् सियोन् इति तस्य नामकरणं कुर्वन्ति सः बालः एवं तस्य वर्धनस्य आरम्भः भवति एतस्मिन् काले एतावत् न तत्र पत्रिकासु लेखनानि केवलं न बेन् यहूदा अन्यान्यकार्याणि आरब्धवान् अनुयायिनाम् अन्यशिक्षकाणाम् अन्यकार्यकर्तॄणां सङ्ग्रहं कृतवान् तत्रापि तदा हिब्रू पाठः भवति स्म कुत्र इत्युक्ते प्रार्थनामन्दिरेषु हिब्रू पाठः भवति स्म एते केचन मिलित्वा तत्र अन्यान्यविद्यालयानां सम्पर्कं कृत्वा विद्यालयेषु हिब्रू पाठस्य व्यवस्था करणीया इति तदपि अङ्गीकृता अभवत् केषुचित् विद्यालयेषु एतद् कतिचन वर्षाणि एतदर्थं गतानि आसन् केषुचित् विद्यालयेषु हिब्रू पाठस्य आरम्भः अभवत् प्रप्रथमकार्यं तदनन्तरं हिब्रू भाषा हिब्रू माध्यमेन पाठनीया इति यदा विचारः आरम्भः अभवत् तदा विरोधः आगतः एकोऽपि विद्यालयः तैः न प्राप्तः एतावति काले एते अन्यदपि कार्यम् आरब्धवन्तः तत्र प्रपञ्चस्य भिन्नभिन्नदेशेभ्यः यहूदियाः आगत्य अत्र भूमिं क्रीत्वा कृषिभूमिं क्रीत्वा तत्र शाश्वताय कृषिकार्यं कुर्वन्ति स्म तेषां साहसकथाः श्रोतव्याः एक्सोडस् इत्यादि कथाः पठन्तु ज्ञायते तत्र मरुभूमिप्रदेशः सः सिकताः सर्वत्र पञ्च फीट् परिमित सिकत निष्कासनं कृतवन्तः कति सहस्र एकर् चिन्तयतु सहस्र एकर् प्रदेशे एक फीट् त्रि फीट् पञ्च फीट् परिमित सिकत निष्कासनं कृत्वा तथा क्रियते चेत् अधः मृद् लभ्यते तत्र तदनन्तरं कृषिः करणीया तादृशपरिश्रमपूर्वककार्यं ते कुर्वन्ति स्म परिश्रमशालिनः ये दिनपूर्ण आदिनं ते सूर्यतापे कार्यं कुर्वन्ति रात्रौ अथवा प्रातः एते तेषां वसतिप्रदेशं गत्वा हिब्रू पाठनम् आरब्धवन्तः एते हिब्रू पाठकरणीयः इति एवं हिब्रू पाठकार्यं
अन्यत्र हिब्रू भाषायां व्यवहारार्थं जनानां प्रोत्साहनं संभाषणार्थं अन्यत्र विद्यालयेषु हिब्रू पाठः एतेन सह हिब्रू भाषायां व्यवहारकरणीयश्चेत् शब्दानां अभावः नूतन शब्दानां संग्रहः करणीयः नूतन शब्दानां निर्माणं करणीयम् एतेषां विचारः नूतन शब्द निर्माणात् पूर्वं प्राचीन हिब्रू वाङ्मये ये शब्दाः सन्ति ते प्रथमं प्रयोगे आनेतव्याः तदनन्तरं तत्र शब्दः न लब्धश्चेत् नूतन शब्द निर्माणं करणीयम् इति तदर्थं प्राचीन हिब्रू साहित्यस्य अध्ययनं घण्टाः घण्टाः यावत् हिब्रू साहित्यस्य अध्ययनं करणीयम् कतिविध कार्याणि प्रतिदिनं करणीयानि तैः चिन्तयन्ति एवमेव दिनानि गच्छन्ति स्म बेन् यहूदा बालः अभवत् त्रीणि वर्षाणि अभवन् बेन् सियान् चत्वारि वर्षाणि अभवन् अन्यः शिशुः जातः द्वितीयशिशुः तृतीयशिशुः चत्वारः शिशवः चत्वारि अपत्यानि अभवन् परन्तु एकैकस्य अपत्यस्य सन्दर्भे अपत्य वर्धनमपि एवमेव अन्यभाषाश्रवणं नास्ति सः प्रप्रथमं कीदृशः आसीत् इत्युक्ते बेन् सियान् तस्य शिक्षणं बेन् यहूदा कथं कारितवान् इत्युक्ते षट् वर्षाणि यावत् सः बालः गृहे एव आसीत् चत्वारि वर्षाणि यावत् गृहे एव एकवारमपि गृहस्य बहिः सः बालः न गतवान् एते बहिः गच्छन्ति चेत् गृहस्य द्वारकीलनं कृत्वा गच्छन्ति किमर्थमित्युक्ते यावत्पर्यन्तं सः हिब्रू वक्तुं न शक्नोति तावत् अन्यभाषां न श्रूयात् लाक् मध्ये ताल अन्तः स्थापितवन्तः बालं भवतु तदपि कथमासीत् बेन् सियान् यदा एकवर्षीयः अभवत् वर्षद्वयम् अभवत् सार्धवर्षद्वयम् अभवत् त्रीणि वर्षाणि अभवन् वदति यहूदा वदति तेन सह सर्वदा हिब्रूभाषायां वक्तव्यम् इति डेबोरा मनसि अपि संशयः आरब्धः एवं चेत् अन्येपि बान्धवाः अथवा मित्राणि सर्वे वदन्ति यत् एषः कदापि न वदेत् एव एषः मूकः भवेत् मूर्खः भवेत् इति बान्धवाः वदन्ति तस्याः मनसि अपि दुःखम् आरब्धं तदा सा एकस्मिन् दिने तावत्पर्यन्तं यदा कदापि विवाहोत्तरं त्रीणि वर्षाणि यावत् सा यदा कदापि पत्युः विरोधवचनं न उक्तवती पत्युः समीपे सन्देहं न प्रकटितवती आसीत् तस्मिन् दिने रुदन्ती गत्वा पृष्टवती किं मम पुत्रः मूर्खः भवेत् वा मूकः भवेत् वा किं वयम् एवमेव कुर्मः वा एवं कुर्मश्चेत् पुत्रः मूर्खः भवेत् इति वदति तदा पतिः बेन् यहूदा वदति अकस्मात् मम पुत्रः हिब्रू भाषायामेव व्यवहारं करोतु इति मम आग्रहकारणतः अकस्मात् मूकः भवति मूर्खः भवति तर्हि अहं पत्रिकासु शिरोनाम लेखनपूर्वकम् अहं जगतः पुरतः क्षमायाचनां करोमि अहं यं विचारं प्रतिपादितवान् सः विचारः असमीचीनः कर्तुम् अशक्यः हिब्रूभाषां व्यवहारपथे आनेतुं न शक्यते इति अहं पत्रिकासु सार्वजनिकरूपेण क्षमायाचनां करोमि तथा तर्हि भवत्याः पुत्रस्य एवं तदर्थं बलिदानं करणीयं वा इति प्रश्नं करोति चेत् मम मातृभाषायाः पुनरुज्जीवनप्रयोगे मम पुत्रः बलिदानं भवति चेत् मम बलिदानमिव तावदपि न्यूनातिन्यूनं शक्यते वा इति विचारं कर्तुम् एतावदपि मूल्यं दातुमहं सिद्धः इति तत् श्रुत्वा सा प्रतिगच्छति परन्तु सौभाग्येन तस्याः घटनायाः मासत्रयानन्तरं सः बालः भाषितुम् आरब्धवान् अनन्तरं सः यथा इतरे वदन्ति तथा हिब्रूभाषायाम् एव वदति अनन्तरं तृतीयपद्ये सर्वेषामपि तथैव भवति परन्तु एतेषां तादृश आग्रहः आसीत् वस्तुतः तादृश कठोर आग्रहः दुराग्रहः एव समग्रभाषायाः पुनरुज्जीवनस्य मूलं तत्र अस्ति किञ्चित् वर्षानन्तरं वस्तुतः चतुर्पञ्चवर्षानन्तरं रष्यातः
पितामही वृद्धा माता आगच्छति पौत्रं पश्यामि पौत्रेण सह क्रीडामि इति रशियातः आगच्छति सा यदा रशियातः क्षम्यतां पेरिस्तः मातामही आगमिष्यति सा यदा आगतवती तामपि एषः एवमेव अवरोधं करोति तस्याः अपि यतः सा हिब्रू भाषां न जानाति भवत्या न भाषणीयम् यावत् पर्यन्तं भवती हिब्रू अभ्यासं न करोति तावत् पर्यन्तं पुत्रेण सह भवत्या दौहित्रेण सह न भाषणीयं चिन्तयन्तु भवन्तः सप्ततिवर्षीया वृद्धा दौहित्रीं पश्यामि इति तावत् दूरतः आगत्य यदा दौहित्रम् अङ्के स्थापयति भाषितुं न शक्नोति दौहित्रः सम्भाषणं कर्तुमिच्छति वाचयति पृच्छति प्रश्नं करोति ये च वक्तुमिच्छति परन्तु एतस्य आज्ञा अस्ति कठोर आज्ञा हिब्रू विना अन्यभाषा न वक्तव्या इति एवं मूलं तादृशं प्रबलम् आसीत् तस्य परिणामतः एते बालाः अपि अन्ये उक्तवन्तः एतत् दृष्ट्वा एतेन सह तावति काले अन्ये केचन शिक्षकाः आसन् हिब्रू शिक्षकाः वस्तुतः ते दशजनाः सम्मिलितवन्तः अष्टशिक्षकाः आसन् अन्यः एकः सामान्यः निरुद्योगी कश्चन अन्यः एकः वणिक् एवं दशजनाः ते सम्मिलितवन्तः प्रधानतया एते अष्टजनाः अष्टजनाः मिलित्वा निर्णयं कुर्वन्ति इतः परम् अस्माभिः सर्वैः अपि अस्माकं गृहे हिब्रुभाषया एव व्यवहारः क्रियते ते अपि निर्णयं कृतवन्तः अनन्तरं ते अपि तथा एवमेव बहुजनाः अनन्तरं निर्णयं कुर्वन्ति प्रथमं दशगृहाणि हिब्रूगृहम् इति घोषितानि भवन्ति हिब्रूगृहम् इति योजना इस्रेल् देशे आसीत् हिब्रूगृहम् एकवर्षानन्तरं यदा दशगृहाणि विंशतिगृहाणि भवन्ति तदा ते उत्सवम् आचरितवन्तः तद्विषये एव एकं पुस्तकम् अस्ति विंशतिगृहाणाम् उत्सव आचरणस्य एवमेव एते तथा बहुजनाः परस्परं हिब्रू गृहे हिब्रूभाषायां व्यवहारः करणीयः इति निर्णयं कुर्वन्ति परन्तु गृहे अपि सुलभतया अङ्गीकारः न भवति एक पेन् केनन् इति एकः सः गृहं गत्वा रोसि इति वा किमपि तस्य पत्न्याः नाम आसीत् गृहं गत्वा वदति एवं हिब्रूभाषायां वदति तदा पत्नी चकिता भवति कथं कस्यां भाषायां हिब्रूभाषायाम् इतः परं हिब्रूभाषायामेव सम्भाषणं करणीयम् इति निर्णयः कृतः इति सा नाङ्गीकरोति पञ्चदशदिनानि यावत् पतिपत्न्योः कलहः भवति वाद्युद्धं भवति सम्भाषणं परित्यक्तं भवति सा पृच्छति वादं करोति किमिदं किमर्थम् एतत् करणीयं भवानेव उक्तवान् प्रपञ्चे या कापि भाषा या मृता पुनरुज्जीविता इति नास्ति उदाहरणं नास्ति इति भवान् उक्तवान् इति पत्नी पृच्छति तदा केनन् वदति नूतन इतिहासनिर्माणार्थं वयम् उद्युक्ताः इति उत्तरं ददाति अन्यस्मिन् दिने ददाति सा पृच्छति एतद् अनिवार्यं वा इति एषः तावता एव आत्मविश्वासेन वदति यदि इस्रेल् राष्ट्रनिर्माणम् अनिवार्यं तर्हि हिब्रूभाषा पुनरुज्जीवनमपि अनिवार्यम् इति उत्तरं वदति परिणामतः सापि अनन्तरम् अङ्गीकरोति हिब्रू भाषायां सम्भाषणम् आरम्भं करोति प्रतिगृहम् एवं वादविवादाः भवन्ति गृहाणां सङ्ख्या वर्धते हिब्रूभाषिणां सङ्ख्या वर्धमाना अभवत् प्रचारकार्यक्रमम् आरब्धवन्तः ते एकवारम् एते सर्वे अपि एतेन यानेन सामान्य उपचत्वारिंशत् जनाः चत्वारिंशद् वा पञ्चचत्वारिंशत् जनाः जेरुसलेम् नगरस्य एकस्मिन् मार्गे हिब्रूभाषायां सम्भाषणं कुर्वन्तः गतवन्तः तस्य दृश्यस्य वर्णनं कृत्वा एकं पुस्तकमस्ति दे स्पोक् हिब्रू आन् द स्ट्रीट्स् आफ् जेरुसलेम् इति एकं तद्विषये एव कथं पार्श्वद्वयतः गृहेभ्यः जनाः आगत्य तद्दृश्यं पश्यन्ति स्म एतद् तस्य वर्णनं सर्वं घटनायाः एवं जनाः हिब्रूभाषां शृण्वन्तु इति प्रचारकार्यमपि आरब्धवन्तः पाठनमपि आरब्धवन्तः नूतनशब्दानां निर्माणकार्यं कुर्वन्ति स्म
एतस्मिन् समये विरोधः अपि अधिकः अधिकः भवति स्म। एतेषां बालानां एते ये गृहेषु विद्रुं वक्तुम् आरब्धवन्तः तेषां विद्यालये प्रवेशः अपि न दत्तः। तदर्थम् एते एव एकं नूतनं शिशुविहारं, वस्तुतः ततः पूर्वमेव एते शिशुविहारम् आरब्धवन्तः। 1892 मध्ये एकं शिशुविहारम् आरब्धवन्तः, हिब्रूमाध्यमशिशुविहारः। परन्तु चत्वारि वर्षाणि यावत् केवलं फलकमासीत् तत्र हिब्रूमाध्यमशिशुविहारः इति, एकोऽपि शिशुः न लब्धः आसीत्। अनन्तरम् एतेषामेव शिशुः यदा तत्र प्रेषितः तदा कक्षा आरम्भः अभवत्। चतुर्वर्षानन्तरं 96 मध्ये तेषां छात्राणां प्रवेशः अभवत्। सः शिशुविहारः अनन्तरं प्रथमकक्षा, द्वितीयकक्षा, एवं क्रमशः हिब्रूमाध्यमशाला वर्धनम् अभवत्। इतरविद्यालयेषु हिब्रूमाध्यमेन पाठयितुं यदा आरब्धवन्तः तदा विरोधः आसीत्। तदर्थम् एते शिक्षकाः स्वविद्यालये पाठयितुं न शक्नुवन्ति, बालानां मातापितरः विरोधं कुर्वन्ति। एते बालेभ्यः उत्कोचं दत्तवन्तः, ब्रैब्, प्रतिमासं 5 नाण्यकानि, तत्रत्य नाण्यकानि बालेभ्यः एकैकबालकाय, कमपि न वदतु, हिब्रूमाध्यमेन पाठयामि इति। तथा वा करणीयम् इति एतेषां तादृश आग्रहः। अनन्तरं कथञ्चित् बालाः तत् जेतव्याः, किं करणीयम् इति तेषाम् एतत् एकं कार्यम् आरब्धवन्तः। कश्चन एषः प्रातः तस्य दिनचरीम्, एकस्य शिक्षकस्य दिनचरीं पश्यतु, प्रातः 7 वा एवं किमपि गृहतः निर्गच्छति, सर्वान् बालान् सङ्गृह्य, स्वविद्यालयस्य बालान् सर्वान् सङ्गृह्य गच्छति। गमनसमये बालैः सह क्रीडन् गच्छति, विद्यालये गच्छति। सायङ्काले पाठ अनन्तरं पुनः, प्रातः सामान्यतः घण्टाद्वयम् एतदर्थं स्वीक्रियते, बालान् सङ्गृह्य क्रीडन्तः गमनार्थं, क्रीडद्भिः गमनार्थं। विद्यालये पाठं समाप्य पुनः एवमेव बालैः सह क्रीडन्तः प्रत्यागच्छन्ति, तदर्थं घण्टाद्वयं स्वीकुर्वन्ति। किमर्थम् इत्युक्ते एतत् बालानां स्नेहः सम्पादनीयः इति, गमनागमनसमये क्रीडासमये हिब्रू पाठः करणीयः इति। एतादृशस्नेहः बालानां शिक्षकाणां च वृद्धम् अभवत्, अत्यन्तं घनिष्ठं, यत् पश्चात् ते बालाः केषाञ्चित् वर्षाणाम् अनन्तरं ते बालाः शिक्षकाणां वचनं श्रुतवन्तः, न तु मातापितॄणाम्। एते सायं गृहम् आगत्य पुनः तत्र पाठार्थम् अन्यग्रामं गच्छन्ति, तत्र पाठं कृत्वा पुनः अन्यग्रामं गत्वा तत्र शयनं करोति। एकग्रामं कृते 3 किलोमीटर्, 5 किलोमीटर् गन्तव्यं, सिकतानाम् उपरि गन्तव्यं, चिन्तयन्तु, मरुभूमिप्रदेशः। सायङ्कालपर्यन्तं पाठं कृत्वा गृहे यदस्ति तत् खादित्वा अन्यग्रामं गत्वा तत्र पाठः, तस्मिन् ग्रामे पाठं समाप्य पुनरन्यग्रामं गत्वा तत्र शयनं, प्रभाते तत्र पाठं कृत्वा पुनः गृहमागत्य गृहे यदस्ति तत् खादित्वा बालकान् सङ्गृह्य गमनम्। एवमासीत् एकैकस्य शिक्षकस्य जीवनम्। एतदर्थमेव आदिनं हिब्रू पाठनम्, एतदर्थमेव समयः। एवं शिक्षकाणां कार्यकर्तॄणां समूहः वृद्धः। बेन् यहूदा एतावति काले, बेन् यहूदा पत्नी डेबोरा, सा एतस्य क्षयरोगः यः, एतावति काले बेन् यहूदां वैद्यः द्विवारं इस्रेल् आगमनानन्तरमपि द्विवारं वैद्यः घोषितवान् आसीत्, एषः इतोपि एकवर्षं जीवति, इतः परम् एकवर्षं जीवति, तावदेव, आहत्य त्रिवारं वैद्येन एषः सद्यः दिवङ्गच्छति इति घोषितमासीत्। तस्य क्षयरोगः डेबोरायाः भवति, सा दिवङ्गता भवति। तदनन्तरम् एतां वार्तां ज्ञात्वा डेबोरायाः भगिनी अनुजा एम्डा इति, सा पेरिस् मध्ये आसीत्, सा ततः टेलिग्राम् ददाति, अहमागच्छामि, मां वृणोतु इति। एतस्य मनसि तदा चिन्ता, एतस्य मित्राणि सर्वे वदन्ति, यहूदा मित्राणि, भवान् एतद् नाङ्गीकरोतु, भवान् दिवङ्गच्छति, सद्यः एव भवतः एतद्
कालः सन्निहितः तस्याः अन्यायं न करोतु जीवनं न नाशयतु इति एषः तदेव पुनः टेलिग्राम् ददाति वैद्यः मां एवं सूचितवान् मम आयुः एतावदेव अतः कृपया मां विस्मरतु इति तन्त्रीं प्रेषयति सा प्रतितन्त्रीं प्रेषयति मम तद्विषये चिन्ता नास्ति अहं तत्र आगत्य भवन्तम् एकवारं पश्यामि चेत् पर्याप्तं मम जीवनं सार्थकमिति प्रतितन्त्री प्रेषयति कृपया मां नयतु इति तदर्थम् एषः पुनः पेरिस् गत्वा तत्समये पुनः अन्यान्य आख्यानां मेलनं कृत्वा धनसङ्ग्रहं सर्वं कृत्वा एतेषां कार्याणि सन्ति किल तां तत्र यथा पूर्वं डेबोरा विवाहः अभवत् तथैव विवाहं कृत्वा तदापि सा हिब्रूभाषाम् एकम् अक्षरमपि न जानाति स्म द्वितीयवारम् अज्ञात हिब्रूभाषां महिलाम् ऊढवान् तथैव वचनं स्वीकृत्य पुनः नौकायाम् आगमनसमये सा षण्मासाभ्यन्तरे अहं हिब्रूभाषाम् अधिगच्छामि इति वचनं ददाति तथैव पुनः पूर्वं यथा तथैव ते अपि तज्जीवनम् आरब्धवन्तः पुनः टेम्डा एते मिलित्वा एतत् ते नूतनपत्रिकाम् आरब्धवन्तः एते एव स्वीयां पत्रिकां यतः अन्यत्र सर्वत्र एवम् उद्योगतः निष्कासयन्ति एतान् नूतनपत्रिकाम् आरब्धवन्तः पत्रिका आरम्भार्थमपि एषा एव पुनः सुवर्णानि एतानि सर्वाणि ददाति तथैव तेषां तत्र कठोरजीवनस्य घटनाः बह्व्यः सन्ति पत्रिका प्रथमदिने एव पत्रिकाकार्यस्य बुधवासरे मुद्रणं सायङ्काले अष्टवादने समाप्तमभवत् गुरुवासरे प्रातः षड्वादने पत्रपेटिकायां निवेशनीयं सर्व तद् पत्रिकाः तद् पुटीकरणमुद्रणानन्तरं तद् पुटीकृत्य तत्र मूल्याङ्कं सर्वं योजयित्वा स्थापनीयम् अष्टवादने पत्रिकाणां बन्धं गृहीत्वा गृहम् आनीतवान् स्वयमेव तस्य अन्यकूलिजनाः न सन्ति पत्नीम् उक्तवान् आगच्छतु साहाय्यं करोतु हेम्डा सह मिलित्वा प्रातः षड्वादने सार्धपञ्चवादनपर्यन्तं षड्वादने उपविष्टवन्तः प्रातः सार्धपञ्चवादनपर्यन्तं निरन्तरं कार्यं कृत्वा तत् समाप्य षड्वादने द्वौ अपि गत्वा पेटिकायां निवेशयन्ति निवेशन अनन्तरम् एषः उक्तवान् इतः परं प्रति बुधवासररात्रि एतत् कार्यं भवत्याः एव तदनन्तरं सा यावत्पर्यन्तं पत्रिकाप्रकाशनं कृतं तावत्पर्यन्तं सा एतत् कार्यं कृतवती एवमेव एकैकं कार्यं न पत्रिकाः पत्रिकासु लेखनानि तन्मध्ये पाठः एषः अपि पाठं करोति धन्यभूता अपि पाठं करोति विद्यालये पाठं करोति पत्रिकासम्पादनं करोति अक्षरसंयोजनं करोति मुद्रणं करोति अन्यग्रामं गत्वा पाठं करोति एतेन सह हिब्रू साहित्याध्ययनं तेन सह एतावति काले एव सः प्रतिदिनं षोडशघण्टानां कार्यं करोति स्म एतावत् कार्यं कर्तुं षोडशघण्टाः प्रतिदिनम् एतदर्थं व्ययीकरोति स्म एतेन सह अन्यत् कार्यं सः आरब्धवान् हिब्रू शब्दकोश तैः एक वर्ड् फ्याक्ट्रि इति आरभ्यते शब्दशाला इति नूतनशब्दाः अपेक्षिताः तदर्थं प्राचीनसाहित्यतः शब्दानां बहिरानयनं तस्य प्रकाशनं नवशब्दनिर्माणं तेषां सङ्कलनम् एक पुस्तकं प्रकाशनीयम् इति शब्दकोशः प्रकाशनीयः इति तस्य सङ्ग्रहकार्यस्य आरम्भं करोति जन्यहुदा कृत्वा बहूनां शब्दानां सङ्ग्रहः प्रतिदिनं रात्रौ तत्र द्विवादनं त्रिवादनपर्यन्तम् एतदेव कार्यं क्रमशः तत्कार्यम् अधिकमभवत् दिने नवदशघण्टाः विंशतिघण्टाः शब्दानां सङ्ग्रहकार्यं शब्दनिर्माणकार्यं करोति स्म प्रकोष्ठे सर्वोपि कागदखण्डानां राशिः तत्र कागदखण्डानां राशिः कदाचित् अव्यवस्थिता कदाचित् कागदं नष्टं भवति पत्नी प्रतिदिनं स्वच्छताकरणसमये एकैककागदखण्डमपि दृष्ट्वा किमपि अवकरं सर्वं दृष्ट्वा क्षिपति अकस्मात् कुत्रापि कोऽपि शब्दः लिखितः स्यात् इति अकस्मात् एकवारम् एकः शब्दः नष्टः अभवत् कुत्रापि कागदखण्डः कुत्रापि नष्टः अधिककागदमपि क्रेतुं तेषां समीपे धनं नास्ति कागदखण्डः नष्टः अभवत् तदा सः वदति पत्नी खिन्ना रुदति एषः वदति दुःखं न करोतु यावत्पर्यन्तं मम जिह्वायाम् एषा हिब्रूभाषा
वैब्रेंट रूपेण अस्ति तावत् पर्यन्तं एतस्य कागदे लिखितस्य एतद् आवश्यकता किम् इति एवं वदति. तदेव अन्तिमं लक्ष्यम् इति सः वदति. जिह्वासु भवेत् इति भावं प्रकटयति. कोशकार्यं तस्य मुद्रणं करणीयं, प्रकाशनं करणीयं गृहे. एवम् एषः एकया रीत्या यज्ञं करोति. एतस्य अन्यमित्राण्यपि एवमेव कार्याणि कुर्वन्ति. ग्रामं ग्रामं गत्वा पाठयन्ति, विद्यालयेषु पाठयन्ति. तदा हिब्रुमाध्यमप्राथमिकशालाः, हैस्कूल्स् एतत् सर्वम् आगतम्. बहु जनाः इदानीं हिब्रु भाषायां वदन्ति. तथैव हिब्रु विरोधिनः अपि अधिकाः अभवन्. एतान् ताडयन्ति स्म, एतत् पाषाणानि क्षिपन्ति स्म बालाः. एते बालाः मार्गेषु गच्छन्ति चेत् यहूदा पुत्रान् एते अन्ये सर्वे पाषाणानि क्षिपन्ति स्म बालानाम् उपरि. अन्यान्य एतद् कुर्वन्ति स्म. एकस्मिन् गृहे एकः कस्मिंश्चित् गृहे एकः बालः किमपि नासिकातः स्रवति खलु, शैत्यं भवति चेत् सिङ्घाणम् इति उच्यते संस्कृतेन. सिङ्घाणम् इति उच्यते नासिकायां यत् तस्य हिब्रू पदप्रयोगं कृतवान् इति कारणतः न्यायालयं गतवन्तः. भाषा अपवित्रीकृता इति न्यायालये वादविवादः भवति, कारागृहं प्रेषयन्ति. एवं नानाविध एतद् भवति. एतेषां मुद्रणालयान् नाशयन्ति. एकः कार्यकर्ता एवं हिब्रू पाठार्थं रात्रौ गच्छति स्म, तस्य पादं कर्तयन्ति. तथापि सः न त्यक्तवान्. पश्चात् सः एतद् स्ट्रेचर् स्वीकृत्य तथैव एकेन पादेन प्रतिदिनं त्रीणि किलोमीटर् गत्वा सः रात्रौ त्रीणि किलोमीटर् गत्वा सः पाठं करोति. एतादृशघटनाः कथाः तेषां कृतं बहु अस्ति. विरोधानां मध्ये ते कथं कार्यं कृतवन्तः इति. बेन् यहूदा तस्य गृहभाटकं दातुं धनं नासीत्. एकं दिनं सः गृहस्वामिना निष्कासितस्तं वीथ्यम् आसीत्. पुत्राणां यदा एतद् अनारोग्यं भवति, चिकित्सां कर्तुम् औषधं नास्ति. एतस्य चिकित्सां कर्तुम् एतद् धनं नास्ति, औषधार्थं धनं नास्ति. तादृश कठोरदारिद्र्यम्, एतस्य सम्पादनं नास्ति. यत्किञ्चित् लभ्यते तद् पुस्तकप्रकाशनार्थं तथा हिब्रुभाषाप्रचारार्थं नूतनशब्दाः ये निर्मिताः सङ्गृहीताः अथवा कथं प्रयोगः करणीयः. जनाः अपभाषणम् आरब्धवन्तः. ते एकं करपत्रं सर्वदा नियतकालिकरूपेण करपत्रं मुद्रापयन्ति स्म. एवं न भाषताम्, एवं भाषताम् इति शुद्धाशुद्धरूपाणि मुद्राप्य वितरन्ति स्म. तदर्थं धनमावश्यकं. लब्धं सर्वमपि प्रतिपैसा एतदर्थं व्ययीक्रियते. एतादृशी कठोरस्थितिः आसीत् गृहे. चिकित्सार्थमपि एतत् नासीत्. तस्य आहत्य अष्ट अपत्यानि भवन्ति. यहूद पुत्र अनन्तरं चिकित्सां कर्तुं धनं नास्ति इति कारणतः अपत्यत्रयं मृतं भवति. केवलं चिकित्सार्थम् एतत् नास्ति इति कारणतः. एकस्मिन् दिने एतावत्पर्यन्तं तस्य गृहे दारिद्र्यमासीत्. तदा रात्रिसमयः प्रातःकालतः बालानां किमपि खाद्यं न आसीत्. तत्र ब्रेड् खादन्ति. ब्रेड् मध्ये अपि ब्रौन् ब्रेड्, ब्लाक् ब्रेड् इति द्विधा अस्ति. ब्लाक् ब्रेड् अत्यन्तं निकृष्टं. तेन सह क्षीरं पातव्यं. वस्तुतः तैलं योजयन्ति, किमपि विशिष्टं तैलं. तैलं नास्ति एव. पानार्थं सामान्यतः क्षीरं तेषाम् आहारः. एवं क्षीरं, ब्रेड् इत्यादि. ब्लाक् ब्रेड् खण्डः अर्धं यावत् आसीत्. पानस्य किमपि एतत् नास्ति एव. प्रातःकालतः बालाः किमपि न खादितवन्तः. एषा हेम्डा अपि अष्टमपुत्रीं वा पुत्रं वा प्रसूतवती आसीत् सद्यकाले एव. स्तन्यं क्षीरं पाययितव्यं. यदि स्वयं तत् अर्ध ब्रेड् खाद्यं खादति तर्हि सा पुत्राय वा अपत्याय स्तन्यं पाययितुं शक्नोति. परन्तु यहूदा पूर्वदिनतः, पूर्वदिनमध्याह्नतः सः उपविश्य निरन्तरं लिखन्नेव अस्ति शब्दसङ्ग्रहः. किमर्थमिति चेत् अनन्तरदिने प्रातःकाले मुद्रणार्थं मुद्रणालयं प्रति दातव्यमस्ति. षड्वादनपर्यन्तं तेन तत् कार्यं समापनीयं. षड्वादनपर्यन्तं कार्यं करणीयं. यदि तस्मै आहारः दीयते तर्हि सः प्रातः पर्यन्तं कार्यं कर्तुं न शक्नोति. नो चेत् सः कार्यं कर्तुं न शक्नोति. एकत्र शिशुः रोदति, नवजातशिशुः रोदिति. अन्यत्र
कार्यं समाप्तं भवेत् प्रातःकालतः रात्रौ सार्ध एकादशवादन समये सा तस्य पुरतः गत्वा आहारं स्थापितवती अर्ध ब्रेड् यद् आसीत् तद् तत्र स्थापितवती सः तत् दृष्ट्वा भवद्भिः खादितं वा इति पृष्टवान् सः यदा कदापि असत्यं न उक्तवती आसीत् तदा आम् अस्माभिः सर्वैः खादितम् इति उक्तवती असत्यम् उक्तवती यतः जानाति चेत् सः न खादति इति सः खादितवान् प्रातः पर्यन्तं कार्यं कृतवान् शिशुः प्रातः पर्यन्तं रोदनं कृतवान् एवं गृहस्य स्थितिः एतादृश कठिनस्थितिः प्रतिगृहं कियत्पर्यन्तम् इत्युक्ते कदाचित् यथा तत्र ब्रेड् भक्षणं क्षीरपानं कदाचित् बेन् यहूदा गृहे ब्रेड् भक्षणसमये पानार्थं हिब्रू भाषा केवलं यदि क्षीरं पीयते तेन सह खादितुं हिब्रू भाषा केवलम् एतादृशानि दिनानि बहूनि आसन् बहूनां कार्यकर्तॄणां गृहे एवं कार्यं कुर्वन्तः ते भाषां परिष्कृतवन्तः वर्धितवन्तः स एव बेन् यहूदा उपविश्य एवं लिखति अनन्तरं तस्य अत्र पृष्ठवेदना भवति सः उपवेष्टुं न शक्नोति चतस्रः घण्टाः पञ्चघण्टाः एव स्थित्वा उत्पीठिकाम् एतावद् उन्नतगात्रकाम् उत्पीठिकां कृत्वा अत्र स्थित्वैव चतस्रः घण्टाः पञ्चघण्टाः षड्घण्टाः स्थित्वैव अध्ययनं लेखनं करोति दृष्टिदोषः भवति उपनेत्रम् एतद् भवति उपनेत्रम् आसीदेव उपनेत्रम् अनन्तरम् तदपि अपर्याप्तम् अभवत् नूतन उपनेत्रं क्रेतव्यं धनं नास्ति तदर्थम् एवम् उपनेत्रम् अत्र स्थाप्यते चेत् मुखे स्थाप्यते चेत् द्रष्टुं न शक्नोति यदि पत्रम् अत्र अस्ति अत्र लेखनीयम् उपनेत्रम् अत्र एवं हस्तेन एवं गृहीत्वा लिखति एवं घण्टाः घण्टाः यावत् लिखति नूतन उपनेत्रं क्रेतुं तस्य समीपे धनं नास्ति ततः तस्य अन्तपर्यन्तं तत्र तस्य पुरतः सर्वदा एकं फलकं भवति स्म लैफ् इस् शार्ट् वर्क् टु बि डन् इस् ग्रेट् एवं किमपि एकं फलकं तस्य पुरतः सर्वदा भवति स्म तदेव तस्य प्रेरणायाः एतद् निरन्तरं कार्यं कृतवन्तः यः बेन् यहूदा केवलं अष्टादशविंशतिमासान् यावत् जीवेत् इति बहुवारं वैद्यैः उक्तं सः बेन् यहूदा अष्टादश वाल्यूम्स् मध्ये शब्दकोशं सङ्कलितवान् अष्टादश वाल्यूम्स् मध्ये तस्य अष्टचत्वारिंशत् वर्षाणि यावत् जीवितवान् इदानीमपि सर्वेपि भाषाशास्त्रज्ञाः इतिहासकाराः एतदेकम् असाध्यम् एकेन मानवेन कर्तुम् असाध्यम् इति इदानीमपि वदन्ति तादृशम् एतद् कार्यं सः निरन्तरं कृतवान् तथैव तावति काले तत्र एवं बहवः बालाः वृद्धाः अभवन् एकसहस्रनवशतपञ्चविंशतितमे वर्षे तत्र शासनेनापि तर्किशासनेनापि हिब्रुभाषा राज्यभाषा इति अङ्गीकृता आसीत् एते बालाः एव ये हिब्रुभाषायां सम्भाषणं कुर्वन्ति स्म ते प्राथमिकविद्यालयः माध्यमिकविद्यालयः अनन्तरं महाविद्यालयः एवम् उपरि उपरि अध्ययनं कुर्वन्तः आगतवन्तः यथा इदानीम् अत्र भारते कान्वेण्ट् मध्ये इङ्ग्लिश् माध्यमेन ये पठन्ति ते विद्यालयेतरसमये अन्यसमये गृहे अन्यत्र वा यथा आङ्ग्लभाषायां व्यवहारं कुर्वन्ति एते अपि युवकाः युवत्यः विद्यालये केवलं न अन्यसमये अपि हिब्रूभाषायामेव व्यवहारम् आरब्धवन्तः तेषां विवाहः यदा अभवत् तेषां मध्ये अनन्तरं तेषाम् अपत्यानि यदा अभवत् तदा हिब्रू मातृभाषी बालानां महान् तदभवत् व्यवहारः अभवत् हिब्रू मातृभाषी बालाः बहवः सृष्टाः अभवन् सामान्यतः एकसहस्र अष्टशत अशीति 1880 मध्ये एतद् आन्दोलनम् आरब्धमासीत् 1925 मध्ये शासनस्य टर्कीशासनस्यापि तस्य अनुग्रहः लब्धः आसीत् चत्वारिंशत् वर्षेषु भाषा पुनरुज्जीविता जाता आसीत् सहस्रशः गृहाणि लक्षशः बालाः जनाः एवं हिब्रूभाषायां सम्भाषणा समर्थाः निर्मिताः कथमित्युक्ते एकः हिब्रू कविः स्वीयम् अनुभवं वर्णयति सः मार्गे गच्छति स्म कश्चन बालः
मार्गे निष्ठीवनं कृतवान् एषः कविः गत्वा बालस्य कर्णं गृहीत्वा एवं न करणीयं कर्णं गृहीत्वा किमपि एवं न करणीयम् इति उक्तवान् यदा कर्णग्रहणं कृतं तदा सः बालः कुपितः जकन् मोरे इति निन्दनं कृतवान् वृद्ध गार्दव इति बालस्य मुखतः वृद्ध गार्दव इति हिब्रू भाषायां श्रुत्वा एषः न निरीक्षितवान् एतस्य महान् आनन्दः जातः मम जीवनं सार्थकमिति सः तत्र वर्णयति एवं बालानां मुखतः अकस्मात् मार्गेष्वपि एवम् आगमनस्य स्थितिः आगता सार्वत्रिकरूपेण हिब्रू भाषा तत्र आगता अनन्तरं देशः यदा स्वतन्त्रः अभवत् तदा अपि अन्यान्यदेशेभ्यः ये आगताः तानपि पाठितवन्तः कियत्पर्यन्तम् इति मन्त्रिणः अपि सर्वे अपि हिब्रू पाठं कुर्वन्ति स्म यत्र कुत्रापि गच्छतु उपहारगृहे आपणे अन्यत्र बस् स्थानके ध्वनिवर्धकतः हिब्रू पाठानां क्यासेट् श्रूयन्ते स्म शासकाः भवन्तु अन्यजनाः भवन्तु सर्वे अपि प्रतिदिनं घण्टाद्वयं हिब्रू पाठं कुर्युः तेषां रेफ्यूजीस् केम्प्स् भवन्ति स्म लक्षशः जनानां तत्र एते हिब्रू शिक्षकान् ट्रक्स् मध्ये नयन्ति स्म पञ्चसहस्र युवकाः युवत्यः हिब्रू शिक्षकारूपेण निर्गताः तान् ट्रक्स् मध्ये नीत्वा तत्र रेफ्यूजी क्याम्प्स् मध्ये नीत्वा तत्र पाठं कर्तुं तद् एवं गच्छन्ति स्म तत्र शासनस्य आशीर्वादेन हिब्रू भाषायाः पुनरुज्जीवनं न अभवत् ते स्वयं ते जनाः ते एतत् कार्यं स्वीकृतवन्तः तत्रापि मूलतः ये केचन हिब्रू शिक्षकाः हिब्रू कार्यकर्तारः केचन आसन् ते प्रथमम् आरब्धवन्तः बहिः सर्वतः अपि तेषां विरोधवातावरणमासीत् ताडनमासीत् प्रहाराः सर्वविधदण्डनानि भवन्ति स्म सर्वमपि सोद्भाते एतत् कृतवन्तः अहोरात्रं कार्यं कृतवन्तः बेन् यहूद् कियत्पर्यन्तं बेन् यहूद केवलम् उदाहरणमात्रम् एतादृश सर्वेषामपि कथाः एकैकमपि बेन् यहूद इव एकैकस्य कथा अस्ति बेन् यहूद अपि शब्दकोशस्य कार्यं कुर्वन्नेव तद् लिखन्नेव अन्तिमश्वासमपि विश्वसितवान् यः कागदराशिः आसीत् कागदखण्डानां राशिः एकैक कागदखण्डे सः शब्दं लिखित्वा स्थापयति तस्य पत्नी अनन्तरं तस्य क्लासिफिकेशन् वर्गीकरणं करोति स्म कागदखण्डानां राशिः आसीत् लिखन् लिखन्नेव तत्र तत् कागदखण्डराशि उपरि एव सः पतति तत्र पतित्वा एव अन्तिमश्वासं सः तस्य गृहस्य अधस्तन भूतल अण्डर्ग्रौण्ड् प्रकोष्ठे तत्रैव सः अन्तिमश्वासं विश्वसिति सर्वे कार्यकर्तारः अपि एवमेव हिब्रू भाषां पाठयन्तः प्रसारयन्तः वदन्तः एव जीवनस्य श्वासं विश्वसितवन्तः ते या मरुभूमिप्रदेशः आसीत् इस्रेल् देशः तां मरुभूमिप्रदेशे राष्ट्रस्य पुनरुज्जीवनं भाषायाः पुनरुज्जीवनं ते अन्येषां साहाय्येन एतत् न साधितवन्तः ये शिक्षकाः कार्यकर्तारः आसन् ते स्वपरिश्रमेण स्वस्य रक्तं स्वेदं कृत्वा प्रयत्नं कृत्वा पराक्रमेण एतत् साधितवन्तः निर्जलभूप्रदेशं भूस्वर्गं कृतवन्तः मातृभाषां प्रपञ्चस्य सर्वभाषाणाम् आवल्यां मूर्धन्यस्थाने ते आनीतवन्तः स्वकर्तृत्वेन स्वत्यागेन अन्येषाम् अनुकम्पया